हरि ओम, नमो नमः। आप सभी का इस चैनल में हार्दिक अभिनंदन है, स्वागत है। अभी आप सभी जैसे कि जानते हैं कि सिद्धांत कौमुदी आदि अनेक पाठ चल रहे हैं। उसमें सिद्धांत कौमुदी की परीक्षा होती है। प्रकरण जैसे पूर्ण होता है उसके बाद परीक्षा होती है। तो सामान्यतः कितना प्रवेश हुआ, कितना उपस्थित हुआ, देख करके पाठ लगा लेना अलग चीज है। लेकिन अगर आपके पास अचानक कोई प्रश्न आते हैं उस प्रकरण से, तो आप उसको कितना उपस्थित कर पाते हैं, कितना उसको बता पाते हैं, ये बड़ी बात होती है। ये एक दिन में नहीं होता है, इसके लिए अभ्यास करना पड़ता है। तो कितना अभ्यास है, कितना परिश्रम किए हैं, ये इससे द्योतित होता है। तो इसी के लिए कि ज्यादा से ज्यादा अभ्यास हो सके, ज्यादा से ज्यादा आपके पास यदि छात्रों के पास यदि अचानक भी कोई प्रश्न आते हैं तो उसको त्वरित शीघ्रता से उसको कैसे समाधान किया जा सकता है, ये शक्ति लाना, इस शक्ति का विकास हो, यही इस परीक्षा का उद्देश्य है, यही इस परीक्षा का मंत्र है। तो उसी को हम शुरू करने जा रहे हैं। तो चलते हैं। सबसे पहले हमारे सत्यम जी हैं, फिर वो ले रहे हैं भैया, क्या नाम है, संयोग भैया। तो चलते हैं। श्री गुरुभ्यो नमः। तर्हि महोदय, भवतां कृते परिभाषाप्रकरणे सर्वप्रथमः प्रश्नः वर्तते। इको गुणवृद्धिः इत्यत्र इका इति शब्दः वर्तते, तत्र दीर्घः कथं न भवति इति। अत्र इकः शब्दः वर्तते, अतः तदनन्तरम् इकास् इति शब्दस्वरूपस्य बोधकः वर्तते, अतः कस्य शब्दस्वरूपस्य? इकास् इति शब्दस्वरूपस्य बोधकः वर्तते। तर्हि शब्दस्वरूपस्य बोधकः वर्तते, तर्हि सुव्यक्ति आगच्छति, अतः शब्दस्वरूपबोधकः वर्तते, अतः नपुंसकलिङ्गः वर्तते। नपुंसकत्वात् सुमनपुंसकत्वात् अनेन सूत्रेण लुग् भवति, तर्हि इकास् इति भवति। अतः अतएव अत्वसन्तस्य धातुः अनेन सूत्रेण सुपरे न भविष्यति, अतः अतएव दीर्घः न भवति। तर्हि सुप्रत्ययस्य लुक् कृतः। आम्। अन्यः प्रश्नः वर्तते। यत्रानेकविधमान्तर्यं तत्र स्थानत आन्तर्यं बलीयः इति परिभाषा वर्तते। अस्याः कथं सिद्धिः भवति? नाम कथं ज्ञायते? कथम् आगच्छति? तर्हि स्थानेऽन्तरतम इत्यस्मिन् सूत्रे तमग्रहणसामर्थ्यात् अस्माभिः ज्ञायते यत्रानेकविधमान्तर्यं तत् स्थानादान्तर्यं बलीयः। कथं तत्सर्वं प्रतिपादनीयं सामान्यतया। तमग्रहणं न क्रियते तदा किं भविष्यति? तमग्रहणो क्रियते तर्हि सूत्रस्य अर्थः भवति प्रसंगे सति स्थानिनः आदेशः स्यात्। सदृशः आदेशः। सदृशः आदेशः स्यात्। तदा तद् अतः तर्हि अग्रिमः प्रश्नः वर्तते। अकृतव्यूहाः पाणिनीयाः, अस्याः अर्थनिरूपणपूर्वकम् उदाहरणं किम्? अकृतव्यूहाः पाणिनीयाः। विशिष्टा ऊहा इति व्यूहः। ऊहा इति शब्दस्य व्युत्पत्तिः कथम्? ऊहा इत्यस्य किमर्थः? ऊह्यते अनेनिति। हीयते अनेनिति ऊहा। आम् आम्। अग्रे तो न कृतः व्यूहः इति अकृतव्यूहः। अतः अस्य अर्थः वर्तते। समासः सम्यक् न जातः खलु। पुनः एकवारम्। विशिष्टा ऊहा इति व्यूहः, न कृतः इति अकृतः। एवमेव। अकृतः व्यूहः
अकृतविवाह ये यही यही इति अकृतविवाह ते अकृत विवाह के अकृत विवाह पाणिनीया नाम पाणिशिष्या तर्हि अस्य अर्थः का अस्य वर्तते? अर्थवर्ति निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यम् अर्थात् यदि निमित्तस्य विनाशः उन्मुख भवति तदनन्तरं कार्यं न कुर्वन्ति। तर्हि अकृत विवाह इति शब्दव्युत्पत्त्या कथम् आगच्छति अयमर्थः? प्रयासः कर्तव्यः। उदाहरणं अकृत विवाह पाणिनीय इत्यस्य उदाहरणं न स्मरति। तत्र स्थानेन्तरतमः इत्यतः एव श्राव्यताम्। स्थाने अन्तरतमः प्रसङ्गे सति प्रसङ्गे सति अन्तरतमादेशः स्यात् यत्तानि गुणान्तरं तत् स्थानतान्तर्यं बलीयः तस्मिन्निति निर्दिष्टे पूर्वस्य सप्तमी निर्देशेन विधीयमानं अन्तरतम आदेशः स्यात् इति नास्ति, अपि तु सदृशतम आदेशः स्यात् तस्मिन् निर्दिष्टे पूर्वस्य सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेणाभ्युक्तस्य पूर्वस्य बोध्यं तस्मादित्युत्तरस्य पंचमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेणाभ्युक्तस्य परस्य ज्ञेयम् अलोन्त्यस्य षष्ठी निर्दिष्टोऽन्तस्यालादेशः स्यात् गिच्चा षष्ठी निर्दिष्टस्य षष्ठी निर्दिष्टोऽन्तस्याल निर्दिष्टस्य निर्दिष्टस्यालन्तस्य षष्ठी निर्दिष्टन्तस्यालादेशः स्यात् निर्दिष्टस्यान्तस्य आदेशः स्यात् एवमेव अस्ति। पाठान्तरमध्ये मूले यत् मूल पुस्तक वर्तते तेनैव पुस्तकेन ज्ञातम्। अतः षष्ठी निर्दिष्टस्य अन्तस्य अलः आदेशः स्यात् गिच्चा अयमप्यन्तस्यैव स्यात् सर्वस्य इत्यस्यापवादः सर्वस्य इत्यस्यापवादः आदेः परस्यद्विहितं तत्तस्यादेर्बोध्यम् अलोन्त्यस् इत्यस्यापवादः अनेकाल्स्य सर्वस्य स्पष्टम् अलोन्त्य इत्यस्यापवादः अलोन्त्यसूत्रापवादः अष्टाभ्यौ सिद्धे तदपि इत्यादौ आदेः परसिद्धे तदपि परत्वादनेन बाध्यते श्रुतेनाधिकारः श्रुतत्युक्तं शब्दस्वरूपमधिकृतं बोध्यम् मन्नित्यान्तरङ्गापवादः नाम उत्तरोत्तरं बलीयः अकृतव्यूहाः असिद्धं बहिरङ्गम् अन्तरङ्गे कृतव्यूहाः पाणिनीयाः निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति इत्यर्थः। नित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः अस्याः परिभाषायाः उदाहरणानि तवद्भिः। तर्हि परनित्य इत्यस्य उदाहरणं वर्तते तुदादिभ्यः परात् नित्यम् इत्यस्य उदाहरणं वर्तते तुदति परात् अन्तरङ्ग इत्यस्य उदाहरणं वर्तते पर उभये देव मनुष्याः उभये देव मनुष्याः परात् अपवाद इत्यस्य उदाहरणं वर्तते गिच्चा। किं परसूत्रं वर्तते किं च अपवादसूत्रं वर्तते? गिच्च परसूत्रं वर्तते। परात् अपवादो बलीयः भवति खलु। परात् अपवादस्य इत्यस्य उदाहरणं वर्तते गिच्च परमस्ति अपवादसूत्रं वर्तते। गिच्च अपवादसूत्रं वर्तते अनेकाल्स्य परसूत्रं वर्तते पर अपवाद इत्यस्य उदाहरणं वर्तते गिच्च अनेकाल्स्य।
अग्रे नित्यात् अन्तरङ्गस्य नित्यात् अन्तरङ्गस्य इत्यस्य उदाहरणं वर्तते दैत्यादि सहिता। नित्यात् नित्यात् अपवाद इत्यस्य उदाहरणं वर्तते पुण्यं श्रीमद्भि नित्यात् अन्तरङ्ग इत्यस्य किम् उदाहरणं दत्तं? नित्यात् अन्तरङ्ग इत्यस्य उदाहरणं नित्यात् अन्तरङ्ग नित्यात् अन्तरङ्ग उभयदेवं न इति तु उक्तं श्रीमद्भिः परात् अन्तरङ्गस्य नित्यात् अन्तरङ्ग इत्यस्य किम्? अच्छा नित्यस्य अन्तरङ्ग नित्यात् अन्तरङ्ग इत्यस्य उदाहरणं वर्तते क्या होता है ह्रस्व नपुंसके प्रातिपदिकस्य। आमस्ति तर्हि उदाहरणं किमस्ति? अच्छा उदाहरणं श्रीपा अत्र सङ्घटनं नित्यात् कयोः सूत्रयोः प्राप्तिः वर्तते किं नित्यसूत्रं? नित्यात् अन्तरङ्ग इत्यस्य उदाहरणं वर्तते ग्रामणि कुले तत्रापि ग्रामणि अन्तरङ्गशास्त्रं किं भवति? ह्रस्व नपुंसके प्रातिपदिकस्य कृताकृत प्रसंग अन्तरङ्ग इत्यस्य लक्षणं वर्तते अल्पापेक्षत्वम् अन्तरङ्गत्वं बहुअपेक्षत्वं नाम तत्र व्युत्पत्त्या कथं लभ्यते? नाम अन्तर्भूतानि इदमिदं किमपि अस्ति खलु अन्तरङ्गशब्दस्य शब्दतः अर्थः कः वर्तते? अच्छा अल्पापेक्षत्वम् अन्तरङ्ग शब्दस्य तर्हि न तु अन्तरङ्गशब्दे अल्पः श्रूयते एवं च अपेक्षा श्रूयते तत् अन्तरशब्दः श्रूयते अङ्गशब्दः श्रूयते। नाम अन्तरङ्गशब्दतः शब्दतः तस्याः किं परिभाषा वर्तते अन्तरङ्गशब्दस्य इति तत् प्रश्नः वर्तते। लक्षणं तु अस्ति अल्पापेक्षत्वम् अन्तरङ्गत्वं समीचीनं वर्तते। शब्दतः किमर्थम् आगच्छति इति नाम अन्तर्भूतानि अङ्गानि निमित्तानि एवमेव तत्र उक्तम्। ग्रामणि कुले अग्रे अन्तरङ्गात् अपवादस्य एवं च नित्यात् अपवादस्य इत्यस्य और अन्तरङ्गात् अपवादस्य अन्तरङ्गात् अपवादस्य अपि न आगच्छति दैत्यादि शीर्षासि नोक्तम् अस्तु। अथ परिभाषा प्रकरणम् इको गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठन्तं पदमुपतिष्ठते अचश्च ह्रस्वदीर्घप्लुत शब्दै यत्राज् विधीयते तत्र अचः इति षष्ठन्तं पदमुपतिष्ठते आद्यन्तौ टकितौ टित् इतौ यस्योक्तौ तस्य गमादाद्यन्तावयवौ स्तः मिदचोन्त्यात् परः अचः इति षष्ठ्यन्तम् अचां मध्ये योऽन्त्यस्तस्मात् परस्तस्यैवान्तावयवो मित् स्यात् षष्ठी स्थाने योगा अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगा बोध्या स्थानं च प्रसंगः स्थानेन्तरतमः प्रसंगे सति सदृशतम आदेशः स्यात् यत्रानेकविधमान्तर्यं तत्र स्थानत आन्तर्यं बलीयः यत्रानेकविधमान्तर्यं तत्र स्थानत आन्तर्यं बलीयः अलोन्त्यस्य षष्ठी निर्दिष्टस्यान्त्यस्याल् आदेशः स्यात् निच्च अयमप्यन्त्यस्यैव स्यात् अलोन्त्यस्य इत्यस्यापवादः सर्वस्य इत्यस्यापवादः आदेः परस्य यद् विहितं तत्तस्यादेर्बोध्यम्
तत्तस्यादेर्बोध्यम् अलोन्त्यस्य इत्यस्यापवादः अनेकाल्सित् सर्वस्य स्पष्टम् अलोन्त्यसूत्रापवादः अष्टाभ्य औस् इत्यादौ आदेः परस्य इत्येतदपि परत्वादनेन बाध्यते स्वरितेनाधिकारः स्वरितत्वयुक्तं शब्दस्वरूपमधिकृतं बोध्यं परनित्यान्तरङ्गापवादानामुत्तरोत्तरं बलीयः असिद्धं बहिरङ्गमन्तरङ्गे अकृतव्यूहाः पाणिनीयाः निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्तीत्यर्थः। अस्तु, तर्हि श्रीमतां कृते सर्वादौ प्रथमः प्रश्नः वर्तते। तर्हि सूत्रमस्ति इको गुणवृद्धि, तस्य सूत्रस्य सर्वादौ सामान्य अर्थः एकदम सामान्यः अर्थः तु वृत्तवयो लिखितं यत् तत् वृत्तिः त्यजतु। नाम गुणवृद्धि शब्द प्रयोज्य यत्र गुणवृद्धि विधीयेते तत्र इतः इति षष्ठन्तं पदम् उपतिष्ठते। नाम फलितार्थः गुणपदम् उच्चार्य वृद्धिपदम् उच्चार्य च यत्र गुणवृद्धि विधीयेते तत्र इकः इति षष्ठन्तं पदम् उपतिष्ठते। तर्हि यत्र प्रश्नः वर्तते यत् वृद्धि यस्य चामादिस्तद्वृद्धम् इत्यस्मिन् सूत्रे एकः इत्यस्य उपस्थितिः कथं न भवति, एकः पदं कथं न गच्छति? तत्र वृद्धिर्यस्य चामादिस्तद्वृद्धम् यतोहि तत्र वृद्धेः विधानं न भवति, अपि तु तत्र वृद्धम् इत्यस्य विधानं वृद्धसंज्ञायाः विधानं भवति। नाम तत्र अनेन अर्थेन तत्र तस्य समन्वयः एव न भवति। वृद्धिर्यस्य चामादिस्तद्वृद्धम् इत्यतः तत्र न गच्छति। नाम यदा सूत्रस्य अर्थः क्रियते यत्र गुणवृद्धि शब्दौ वर्तेते तत्र एकः इति षष्ठन्तं पदम् उपतिष्ठते इति, तदा वृद्धिर्यस्य चामादिस्तद्वृद्धम् इत्यत्र वृद्धिपदं श्रूयते, अतः एकः इत्यस्य उपस्थितिः भवितव्या। तत्र कथं न भवति मूले इदं प्रश्नं वर्तते। अतः तत्र गुणवृद्धिपदयोः अनुवृत्तिः क्रियते। तर्हि यत्र अथवा तत्र गुणवृद्धिपदयोः अनुवृत्तिः क्रियते। नाम यदा सिद्धान्ते अर्थः भवति, किमर्थः भवति? यत्र गुणवृद्धि आदेशनिष्ठ विधेयता प्रयोजकं यत्र गुणपदम् अथवा आदेशनिष्ठ विधेयता प्रयोजकं यत्र वृद्धिपदं तत्र आदेशनिष्ठ विधेयता प्रयोजकं तत्र सः विधेयः नास्ति। यतोहि विधेयत्वं नाम प्रथमान्तपद प्रयोज्य विषयताश्रयत्वं विधेयत्वम्। अत्र यद्यपि वृद्धम् इति प्रथमान्तपद प्रयोज्य विषयताश्रयत्वं तत्र वर्तते, अथ च वृद्धि इत्यत्रापि वर्तते, परं तस्य निष्कृष्टं लक्षणं वर्तते प्रतिबन्धकाभाव विशिष्ट प्रथमान्तपद प्रयोज्य विषयताश्रयत्वं। तर्हि तत्र नाम तत्र प्रतिबन्धकः अस्ति, प्रतिबन्धकाभावः नास्ति। कः प्रतिबन्धकः? तत्र प्रतिबन्धकत्वं नाम किं तत्र? तर्हि उच्यते तत्र यत् शब्दयोग्यत्वम् अथ च प्रथमान्तपदापेक्षया प्राथम्यम्, अतः तदेव प्रतिबन्धः नाम प्रतिबन्धकाभाव विशिष्टः तत्र कर्तव्यः खलु। कुत्र नाम कथं प्रथमान्तपदापेक्षा प्राथम्यं वर्तते? एवं च तत्र वृद्धिर्यस्य चामादिस्तद्वृद्धमित्यत्र यस्य इति यत् पदं वर्तते, अतः यत् शब्दस्य योगः अस्ति, अतः इति अयं प्रथमः प्रतिबन्धकः। अपरः प्रतिबन्धकः अत्र वृद्धम् इति प्रथमान्तं पदं वर्तते, तत् प्रथमान्तपदापेक्षया अस्य वृद्धि इति पदस्य प्राथम्यं वर्तते। अत्र सूत्रे वृद्धिर्यस्य चामादिस्तद्वृद्धम्, अतः अत्र वृद्धम् इत्यपि प्रतिबन्धकम्, अतः प्रतिबन्धकाभाव विशिष्ट प्रथमान्तपद प्रयोज्य विषयताश्रयत्वं वृद्धि इत्यस्मिन् नास्ति, अतः अत्र अयं विधेयः एव नास्ति। विधेयः नास्ति चेत् अत्र इकः नास्ति, अतः इको गुणवृद्धि इत्यनेन इकः नाम अन्यथा संदेहः स्यात् प्रथमान्तपदं विधेयत्वं अस्त्येव तर्हि विधेयत्वं विधेयता वृद्धिपदस्य सर्वं वर्तते, अतः इकादिपदस्य उपस्थितिः कथं न भवति? प्रतिबन्धकस्य सत्त्वात् अत्र विधेयता एव नास्ति। समीचीनम्। द्वितीयः प्रश्नः वर्तते, मूले अष्टाभ्य औस् इत्यादि पङ्क्तिः आगता वर्तते, तत्र अस्याः पङ्क्तेः तत्त्वबोधनीयनुसारेण व्याख्या कर्तव्या। अष्टाभ्य औस् इत्यादौ आदे परस्य इत्येतदपि परत्वादनेन बाध्यते। नाम
यथा सूत्रं वर्तते अष्टाभ्य औ तत्र अष्टम शब्दात् औ अष्टम शब्दात् जस् विभक्ति वर्तते जस् विभक्ति वर्तते तत्र अष्ट कृतात् निर्देश बलेन अष्टम शब्दा तत्र अष्टम शब्दात् अष्टम शब्दात् परयोः अपि अष्टं शब्दस्य जससोः दीर्घः कर्तव्यः पुनश्च तत्र आत्मं भवति औस् आदेशः भवति तर्हि तत्र आदेः परस्य इति सूत्रस्य अपि प्राप्तिर्वर्तते कथम् इति चेत् आदेः परस्य इति सूत्रस्य अर्थः अस्ति परशब्दम् उच्चार्य यत्र परस्य स्थाने कार्यं विधीयते तत्र आदेः अलः इति पदद्वयम् उपदिश्यते तर्हि अत्र परशब्दम् उच्चार्य औस् आदेशः विधीयमानः वर्तते परशब्दस्य लाभः कुतः भवति कुत्र अष्टाभ्य औचित्यत् तस्मादित्तरस्य अथ च अनेकाल् सर्वस्य इत्यनेन अयं षित् आदेशः वर्तते अतः सम्पूर्णस्य स्थानिनः स्थाने प्राप्तः वर्तते परम् इदानीम् इत्यनेन नाम अनेकाल् सर्वस्य इत्यनेन सूत्रेण अष्टाभ्योस् इत्यादौ आदेः परस्य इति सूत्रं परत्वात् बाध्यते नाम परत्वात् एतत् सूत्रं पूर्वं भवति अथ च एतत् सूत्रं परमस्ति अतः परत्वात् एतत् सूत्रं तत् सूत्रं नाम आदेः परस्य इति सूत्रं बाधते अतः तत्र औस् आदेशः एव सित्वात् भविष्यति न तु तस्य आदेः स्थाने भविष्यति यदि तु पङ्क्त्याः अर्थः वर्तते तत्त्वबोधनेनुसारेण किमपि तत्त्वबोधनीयनुसारेण तस्मादित्तरसादे इति न सूत्रितम् तर्हि यथा तत्र उच्यते तस्मादित्तरस्य आदेः इति तु न सूत्रितम् अर्थात् अत्र कैश्चित् सूत्रकरणस्य का आवश्यकता नाम यथाश्रुत सूत्रं यथा वर्तते आदेः परस्य अनेकाल्स्य सर्वस्य पुनः तदनन्तरं तत्र वर्तते तस्मादित्तरस्य तर्हि एतादृशं नाम यथाश्रुतं वर्तते तस्य आवश्यकता नास्ति अपि तु तत्र दोषोऽपि किमपि दोषः कः वर्तते तत्र यथा सूत्र स्वीकारे का समस्या कः समस्या अरे यथा सूत्रमस्ति तथैव स्वीक्रियताम् किमर्थं तत्र परिवर्तनः क्रियते अस्तिर्भु परिवर्तने किमपि कारणं भवति क्या लघुता गुरुता क्या लाघवं भविष्यति अथ च एक सूत्रं भविष्यति नाम पुनः यदि नाम एकस्मिन् एव एकः एव न्यासः क्रियते तर्हि एक सूत्रं भविष्यति अथ च लाघवम् अस्ति नाम तस्मादित्तरसादेः तत्र परस्य पुनः आवश्यकता नास्ति तस्मादित्तरस्य तस्मात् उत्तरस्य इति अनुवर्तते अतः तस्मादित्तरस्यादेः इति किमर्थं न सूत्रकरणे इति लाघवमस्ति तर्हि लाघवात् अयमेव कर्तव्यः लाघवात् इदमेव सूत्रं कर्तव्यं तदा उच्यते यदि अनेकाल्सित् इदमेव सूत्रं कर्तव्यं तर्हि अनेकाल्सित् सर्वस्य इत्यनेन इदानीं तस्मादित्युत् यथा आदेः परस्य इति सूत्रस्य बाधा क्रियते परत्वात् तथैव तस्मादित्युत्तरस्य इति सूत्रस्यापि बाधा करिष्यते एतेन अनेन सूत्रेण यदि अनेन सूत्रेण तस्मादित्तरस्य इति सूत्रस्यापि बाधो भविष्यति तर्हि एकम् उदाहरणं वर्तते एकः प्रयोगः भवति ब्राह्मणा अष्टौ तत्र अष्टम शब्दात् पूर्वस्यापि जस् प्रत्ययस्य औस् आदेशस्य आपत्तिर्भविष्यति ब्राह्मणाष्टौ इत्यत्र सिद्धमस्ति सर्वम् उच्यते तर्हि उच्यते अत्र तु नाम सिद्धमेव अस्ति यथा भुक्तवन्तं प्रति मा भुङ्क्ताः इति उच्चारणे सह नाम तस्य तद् व्यर्थमेव अस्ति तथैव अत्र इदानीं तु औस् आदेशः अष्टम शब्दात् परः जातः इदानीं तु प्राप्तः एव नास्ति तर्हि उच्यते वाक्यसंस्कारपक्षे यदा वाक्यसंस्कारपक्षः यत्र भवति तत्र आपत्तिः अस्ति तत्र समस्या अस्ति यथा ब्राह्मण जस् अष्टन् जस् एतादृशी स्थितिः अस्ति इदानीम् अनेन सूत्रेण अनेकाल् यदि तस्मादित्युत्तरस्यादेः इति सूत्रः न्यस्यते तर्हि सूत्रं यदि न्यस्यते तर्हि यथा अनेकाल् इत्यनेन आदेः परस्य इत्यस्य बाधः कुत्र न्यस्यते अनेकाल् सूरस्य इति सूत्रात् प्राक् तदैव समस्या आगच्छति अन्यथा समस्या नास्ति
अन्यथा भिन्ना समस्या वर्तते। तदा एव तर्हि तस्मादुत्तरस्य इति सूत्रस्यापि बाधः क्रियते। यदि बाधो भविष्यति तर्हि इदानीम् अष्टाभ्योः इति सूत्रस्य अर्थो भविष्यति अष्टम शब्दावधिक जस् प्रत्ययस्य औसादेशः भवति। कथं तर्हि तर्हि जस् इदानीं पूर्वमपि ग्रहीतुं शक्यते अथ च परमपि ग्रहीतुं शक्यते। कथमिति चेत् तर्हि अत्र व्याकरणे अपि आचार्यः व्याप्तिन्यायं स्वीकरोति। यथा एकं सूत्रं वर्तते प्राग्रीस्वरान्निपाताः इति। तत् प्राग्रीस्वरान्निपाताः इत्यस्मिन् नाम केवलं प्रागीस्वरान्निपाताः इति कथनेपि प्रत्यासत्तिन्यायेन अधिरीश्वरे इति सूत्रमेव अवधित्वेन स्वीकर्तुं शक्यते। परं तत्र रेफ विशिष्टम् उच्चारणं तत्र आचार्येण कृतं तेन बुध्यते यत् अत्र व्याप्तिन्यायः व्याकरणे नाम स्वीकरोति आचार्यः। कथं यदि प्रागीस्वरान्निपाताः इति भविष्यति तर्हि तद् अधिरीश्वरे सूत्रम् आगमिष्यति एव। परं यत्र यत्र ईश्वरशब्दः तत्र तत्र अस्य अधिकारः एवं यदि कश्चन व्याप्तिन्यायं स्वीकरोति तर्हि तत्र किं सूत्रं वर्तते ईश्वरे तोषुङ्कसमम् इति सूत्रमपि औधित्वेन स्वीकर्तुम् अस्माभिः शक्नुमः। अतः तत्र रेफ विशिष्टस्य ग्रहणं कृतं। तथैव अत्रापि यत्र यत्र औधित्वं तत्र तत्र पूर्वशब्दः अथ च परशब्दः तर्हि अथ च पूर्वशब्दः परशब्दः अधरशब्दादयः अपि भवन्ति। परं शास्त्रे तु पूर्वं परमेव कार्यं भवति। अतः यथा अष्टम शब्दात् जस् परे परः परे वर्तते तथैव अवधि यथा पूर्वस्य भवति परस्य यथा पूर्वस्य भवति। तर्हि अष्टम शब्दात् पूर्वः यः जस् प्रत्ययः तस्यापि औसादेशस्य आपत्तिर्भविष्यति। अतः तस्मात् प्राङ् न सिद्धान्ते तु नाम यथा श्रुतमेव स्वीकृतं। यद्यपि अत्र अपि पक्षद्वयं वर्तते। अत्र केचन आचार्याः सन्ति ते मनोरमां यथा श्रुत निराकरण परतयैव योजयन्ति। नाम ते वदन्ति यत् स्वरूपं शब्दस्य शब्दसंज्ञा इत्यस्मात् प्राङ् न सूचितम्। एवं वक्तुं न शक्नुमः यत् अनेकांशे सर्वस्य अरे किं वर्तते तस्मात् इतरस्य आदेः इति न सूचितम् इति नास्ति। इत्यस्य अर्थः स्वरूपं शब्दस्य शब्दसंज्ञा सूत्रितम् अपि तु अनेकाल सित् सर्वसित् इत्यस्य प्राक्करणेऽपि न क्षति। कथं तर्हि तत्र अस्माभिः किं क्रियते तत्र तस्मादितरस्य आदेः इति वाक्यद्वयं क्रियते। तत्र अर्थात् नाम यह समस्या वर्तते ब्राह्मण इत्यत्र निराकरणं तत्र निराकरणं क्रियते। कथं निराकरणं भविष्यति तर्हि तस्मादितरस्य इत्यस्य अर्थः पञ्चमी निर्देशेन यत् कार्यं तद् उत्तरसम्बन्धी अनेकांशे सर्वस्य प्रागेव क्रियते। तर्हि इदानीम् अर्थात् सा एव भविष्यति। नाम पञ्चमी निर्देशेन यत् कार्यं तद् उत्तरसम्बन्धी अथ च परशब्दमुच्चार्य परस्य स्थाने कार्यमिति तत्र आदे अवस्थाने भवति। अतः एकः न्यायः वर्तते अनन्तरस्य निर्वा भवति प्रतिषेधो वा इति न्यायेन अत्र आदेः परस्य इत्यस्यैव बाधः अनेन इत्यनेन क्रियते। तस्मात् इत्यस्य इत्यस्य न क्रियते चेत् यथा श्रुतं नाम आदेः परस्य अनेकाल् सर्वस्य तस्मात् इत्यस्य इति करणेऽपि क्षतिः नास्ति। नाम इति कृतं वर्तते तत्तु नाम अदृष्टप्रयोजनकं वस्तुतस्तु तस्मादितरस्य आदेः इति अस्मात् प्राकर्तुं शक्यते इति तत्र आशयः। अष्टाभ्यां आगच्छति तदा पूर्वस्य न प्राप्ति तर्हि ब्राह्मणस्य समीचीनम्। अन्तिमः प्रश्नः वर्तते। अन्तिमः तु नास्ति खलु तृतीयः प्रश्नः वर्तते। तस्मिन् इति परिभाषायाः संहिताधिकारस्य च कथं विषयभेदः तत्र प्रश्नः अवगम्यते न वा? तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रस्य अर्थः अस्ति नाम औपश्लेषिकादिकरणस्य प्रश्नस्य कः आशयः नाम अत्र
नाम वर्णकृत व्यवधानं स्वीक्रियते नाम यथा इको हम्म। इको इति सूत्रम् अस्ति। हम्म। अत्र संहिता या अधिकारः वर्तते, संहितानाम् अर्धमात्राधिक कालव्यवहार शून्यत्वं वर्तते। बनाने संहिता यदा भवति तदा अव्ययितस्यैव कार्यं भवति। अव्ययिते इत्यागच्छति चेत् अव्ययितस्यैव कार्यं भवति। तेन तयापि परिभाषया तर्हि कार्यं तु एकमेव। तर्हि एकेनैव अव्ययितस्य सिद्धम् अव्ययितत्वलाभः सिद्धः। सिद्धः। तर्हि किमर्थम् उभयोः उभयस् परिभाषायाः संहिताधिकारस्य कथं तत्र संगतिः भवति? तत्र इको यस् इति प्रसंगे तु नाम संहिताधिकारः इति संहिताधिकारः वस्तुस्तु प्रत्याख्यातः वर्तते। बुद्धिन्यां वस्तु संगतिः कृता वर्तते। वदतु तत्त्वबोधिन्यां तत्त्वबोधिन्यां तु तत्र संहिता तदनुसारेण वर्तते। वस्तुतस्तु प्रत्याख्यातः वर्तते। संहिताधिकारः नाम अर्धमात्राधिककालव्यवाय संहितात्वं नाम अर्धमात्राधिककालव्यवाय शून्यत्वम्। अनयोः विषयभेदः भवति। तत्र प्रतिपादितमस्ति यत् संहितायाः विषयः भिन्नः वर्तते। अपि च अव्ययिते इत्यस्य विषयः भिन्नः। अस्य विषयः नाम वर्णकाले नाम यत्र नाम संहिताधिकारेण किं कृत निषेधः, किं कृत व्यवहारस्य निषेधः। कालकृत निषेधस्य एव ग्रहणं भवति, नाम ग्रहणं क्रियते। अपि च अत्र वर्णकृत व्यवधानस्य निषेधः भवति। अतः संहिताधिकार बहिर्भूताः ये विधयः ते काल नाम कालव्यवाये भी सम्भवन्ति। यथा अग्नाविष्णु इति अग्नाविष्णु पुनः इति अस्ति। तत्र अग्नाविष्णु एव अस्ति खलु। अग्नाविष्णु एव अस्ति। अत्र किं भवति? अत्र देवता दुर्देवता इत्यनेन आनङ् भवति। अत्र अवग्रहः अस्ति। अग्नि इत्यत्र अवग्रहः अस्ति। तर्हि अवग्रहः नाम एकमात्रिक कालव्यवधानम् अवग्रहः, मात्राकालिक व्यवहारः अवग्रहः। अतः अत्र एकमात्रिक व्यवधानं वर्तते। तर्हि अत्र संहिता नास्ति। परम् अयं यः विधिः सः संहिताधिकार बहिर्भूतः अस्ति। अतः अत्र कालव्यवाये अपि अयं विधिः सम्भवति। अतः अत्र आनन्दो भविष्यति देवताद्वन्द्वे इत्यनेन। अग्रे अस्ति यत्र अनेकविधम् आन्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इति परिभाषा कथं सिद्धा भवति? परिभाषा केन सूत्रेण ज्ञापिता भवति? अत्र स्थाने पदं नाम षष्ठीस्थाने योगा इत्यनेन स्थाने इति पदस्य अनुवृत्तिः भविष्यति। पुनः स्थाने ग्रहणं कृतं वर्तते। अतः तेन स्थानेऽन्तरतमः इति सूत्रं विरचितं। तेनैव इयं परिभाषा ज्ञापयति। यत्र अनेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः। तत्र मन्यः उदाहरणं चेता इति वर्तते। भेदः भवति खलु। स्थानेति अन्यो योगः, अन्तरतमेति योगः। तत्र क्लेशः। सर्वालो वृत्तिः एको गुणवृत्तिः इत्यत्र। इको गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धिः विधीयते तत्र इका इति षष्ठ्यन्तं पदम् उपतिष्ठते। अचस्य ह्रस्वदीर्घप्लुतशब्दैः यत्र विधीयते तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते। षष्ठी स्थाने योगा अनिर्धारित संबंध विशेषः। षष्ठी स्थाने योगा बुद्ध्या स्थानं च प्रसंगः। स्थानेऽन्तरतमः प्रसंगे सति सदृशत्वम् आदेशः स्यात्। यत्रानेकविधमान्तर्यं तत्र स्थानतान्तर्यं बलीयः। अलोन्त्यस्य षष्ठी निर्दिष्टो अन्तःसालादेशः निर्दिष्टस्य अन्तःसाला आदेशः स्यात्। गिच्च अयमपि अन्तस्यैव स्यात्। स्वरितेनाधिकारः स्वैतत्वयुक्तं शब्दस्वरूपमधिकृतं बोध्यं परनित्यान्तरङ्गा प्रवादानां उत्तरोत्तरं बलीयः। असिद्धं बहिरङ्गम् अन्तरङ्गे अकृतव्यूहाः पाणनीयाः। निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न करोति इत्यर्थः। न कुर्वन्ति इत्यर्थः। परिभाषाप्रकरणम्। तर्हि प्रथमः प्रश्नः वर्तते श्रीमतां कृते।
अकृतव्यूहाः पाणिनीयाः अस्योदाहरणम् अर्थश्च कः एवं च कथम्। लगा आखिरी का तर्हि प्रयासः तु कर्तव्यः। अकृतव्यूहः इत्यस्य शब्दसिद्धिः कथं भवति। नहीं लगा तो लगाया आखिरी का अग्रे वर्तते तस्मिन्निति सूत्रस्य अर्थः कः। आम्, तो ना कृता कृता आम्, विशिष्टा हुआ विवाह बहुरी समासः कर्तव्यः। अकृता विवाहः यैः यही ते अकृत विवाह पाणनीय पाणनीय से विवाह इत्यस्य तात्पर्यं निमित्तं विनाशं दृष्ट्वा तदेव अस्ति शब्दतः आगच्छति अकृतकार्या आम्, किम् अकृतकार्यं लिखितमस्ति किम् अकृतकार्या अकृतकार्या इत्यर्थः अकृतकार्या चेत् शास्त्रस्य सर्वेषां शास्त्राणां वैयर्थ्यम् आगच्छति कुत्र प्रवृत्तिः एव न भविष्यति। कार्यमेव न कुर्वन्ति चेत् किं भवति वैयर्थ्यं शास्त्राणां वैयर्थ्यम् अतः विनाशे संभाविते विनाशोन्मुख निमित्तकं कार्यं न कुर्वन्ति। भावी निमित्त विनाशे इत्यस्य अध्यारो भवति भावी निमित्त विनाशे द्विशब्दतः खलु आगच्छति। द्विशब्दतः आगच्छति विशिष्टा ऊहा इति निश्चिता ऊहा इति विशिष्टा निश्चय ऊहा इत्यस्य अर्थः निश्चयः क्या विशिष्टा ऊहा विशिष्टः निश्चय शास्त्र प्रवृत्ति विषयः निश्चय क्या तो कैसा न करता शास्त्र प्रवृत्ति विषय निश्चय यही से अकृत विवाह तो शास्त्र प्रवृत्ति विषय निश्चय नहीं करते हैं कब नहीं करते हैं भैया क्या भावी निमित्त विनाशी जैसे अध्यारो भावी निमित्त विनाशे सती न करता विशिष्टा विवाह अर्थात शास्त्र प्रवृत्ति विषय निश्चय यही से अकृत विवाह है तो निमित्त भावी निमित्त विनाशे संभाविते अकृत कार्य भवन्ति पाणिनीया है भावी निमित्त विनाशे निमित्त की भावी में भविष्य में क्या हो विनाश संभावना हो तो पहले ही क्या नहीं होते पाणी कार्य नहीं करते अकृत कार्य भवन्ति ये अर्थात उदाहरणं तत्र किमस्ति तत्र वसुवन्तशब्दः वर्तते तत्र वसवन्त वर्तते एवं च तर्हि अत्र इट् प्राप्तं वर्तते सेद्वस् इत्यत्र एवं च अत्र सेद्वस् समग्रस्य प्राप्तं वर्तते वकारम् उद्देश्य तत्र वस् वर्तते अतः प्राप्तं वर्तते किन्तु अग्रे तत्र सम्प्रसारणं भविष्यति यदि इट् क्रियते वकारम् उद्देश्य तथापि तस्य विनाशम् उन्मुखं वर्तते बलादित्वम् उन्मुखं वर्तते अतएव तत्र बलादित्वस्य विनाशम् उन्मुखं बलादित्वस्य विनाशम् उन्मुखं वर्तते अतः तत्र इटागमनः भवति। अग्रे अस्ति तस्मिन् इति सूत्रस्य अर्थः कः इति एवं च पूर्वस्य इति किमर्थं तत्र तस्मिन् इति निर्दिष्टे पूर्वस्यैव इति किम् पूर्वस्यैव तत्र दद्यन्तं इति तत्र तस्मिन् इत्यत्र सप्तम्यं तत् इति सप्तम्यन्तं पदं वर्तते एवं च इति शब्दबलात् इति शब्द प्रसिद्ध पदार्थस्य विपर्यासको भवति अतः तत् इति सप्तम्यन्त पदार्थस्य बोधः इति किं भवति प्रसिद्ध पदार्थस्य विपर्यासः भवति तत्र लोके अप्रसिद्ध पदार्थस्य विपर्यासः न भवति नास्ति यथा लोके शब्दः शब्दपरः शास्त्रे लोके शब्दार्थपरः शास्त्रे शब्दः शब्दपरः प्रसिद्ध विपर्यास कर्तुम् इत्यस्य किं तात्पर्यम् तो ये शास्त्रे शब्दः शब्दपरः भवति अतः शब्दस्य अर्थपरः क्रियते तर्हि शास्त्रे शब्दः शब्दपरः इति प्रसिद्धः वर्तते तस्य वैपरीत्यं भवति अतः तत्र तत् इत्यनेन सप्तम्यन्तपदस्य बोधः भवति शास्त्रे कुत्र अस्ति शास्त्रे विपर्यास कर्तुं भवति तस्य अथवा या विपर्यासकः भवति तस्य यः प्रसिद्धत्वं तु यस्य विपर्यासकं भवति इति शब्दः पदार्थ विपर्यासकः इति प्रसिद्धः क्या पदार्थ विपर्यासकः कर्तुं प्रसिद्धत्वं वर्तते कुत्र इति क्या यथा कवित्वमः इत्यत्र क्या सर्वत्र यथा इति भवति चेत् किं भवति पदार्थस्य विपर्यासो भवति इति शब्दे प्रसिद्ध पदार्थ विपर्यासकत्वं वर्तते लोके शब्द लोके शब्दार्थपरः शास्त्रे शब्दः शब्दपरः तो यत् तत् इति शब्दपरः वर्तते लोके कुत्रापि अस्ति एवं यत्र इति शब्दपरः अपि भवति
शब्दः शब्दपरः अपि भवति अर्थात् शब्दः शब्दस्य बोधकः भवति इति शब्दबलात् एवं भूतः लोके उदाहरणमस्ति कुत्रापि लोके हाँ? अरे अधुना एव मया उक्तं गवित्यवः हाँ लोके एव अस्ति हाँ गौ वर्तते इत्युक्ते गोपदार्थः अस्ति इति ज्ञानं भवति किन्तु गवि इति यमः इत्युक्ते गौ इति शब्दम् हाँ इति अतः शब्दः अर्थः भवति तो इतत्र सप्तम्यन्त पदार्थस्य बोधो भवति एवं च या सप्तमी आगच्छति तत्र निर्दिष्टे तनेन सामानाधिकरण्याय तत्र सप्तमी वर्तते एवं च तत्र सप्तमी अत्र कः सप्तमी सप्तम्यन्त पद इति तत्र एवं च अत्र यदि तस्मिन् इत्यत्र अनुकरणं स्वीक्रियते तर्हि तत्र भाष्यकारेण गम्य स्वादिगमनं नित्यं सूत्रेऽस्मिन् तस्मिन् इति निर्दिष्टे पूर्वं तस्माद् इत्यत्र उभयोः प्राप्तिं कृत्वा तत्र परत्वात् तत्र षष्ठीकृता वर्तते तत्र पंचमी कृता वर्तते अतः तत् असंगतं स्यात् पंचमी निर्देशो बलीयान् परत्वात् अतः तत् सप्तम्यन्तानुकरणम् इति नैव स्वीकर्तुं शक्यते अतः एवं च अत्र कः सप्तमी तर्हि तत्र भाष्यकारेण एव उक्तं वर्तते यत् वर्णस्य वर्णान्यत्रेण साकम् उपश्लेषः सम्बन्धः अतः अत्र औपश्लेषिका सप्तमी वर्णस्य वर्णान्यत्रेण साकं भवति तर्हि औपश्लेषिकाधिकरण सप्तम्यन्त पद घटिते शास्त्रे निर्दिष्टे एवं च पूर्वस्य पदद्वयं तिष्ठति यथा इकोयचित्यस्य इत्यत्र उपश्लेषिका अधिकरण सप्तम्यन्त पद अचि इति तद् घटित शास्त्रिको यणचि अतः तत्र अव्यवहित पूर्वस्य इति पदद्वयं तिष्ठति तथा च अर्थः भवति पूर्वस्य का स्थाने यण् स्यात् अचि परे संहितायां विषये अतः तत्र सुधीपास्य इत्यत्र धकारोत्तरवर्ती कारस्य स्थाने किं भवति यण् भवति अतः सुधीपास्य इति सिद्ध्यति एवं च अत्र पूर्वस्य इति किं तो यत् पूर्वस्यैव इति किं तो यत् यदि पूर्वस्यैव इदं न दीयते तर्हि तत्र अर्थः भवति इकस्थाने अर्थात् अव्यवहिते अचि तर्हि यदि एवम् अर्थः क्रियते तर्हि दध्युत्कम् इत्यत्र दधि इत्यस्य कारस्य स्थाने यड् भवति किन्तु यदि उकारमपि तत्र इक इत्यनेन गृह्यते तर्हि तस्मात् अव्यवहिते तु पूर्वमपि ग्रहीतुं शक्यते परमपि ग्रहीतुं शक्यते तर्हि तत् अव्यवहितम् इकारः परे मिलिष्यति तर्हि उदकं या उदकम् इत्यत्र घटका उकारात् तस्य स्थाने यणापत्तिदोषः वर्तते अतः एव पूर्वसिदमपि आगच्छति नाम तदार्थो भविष्यति अव्यवहित अच्छमपि विहारे एकस्थाने यण् स्यात् अव्यवहित अव्यवहारे हाँ पूर्वस्य यदि न दीयते तदा आम् तदैव हाँ तदा किं भवति तदा इकस्थाने अर्थात् अव्यवहिते अचि तर्हि अव्यवहिते पूर्वमपि ग्रहीतुं शक्यते परमपि ग्रहीतुं शक्यते तर्हि दध्युत्कम् इत्यत्र उकारम् उद्दिश्य अव्यवहिते पूर्वे इकारः वर्तते अतः तत्र यणापत्तिदोषः वर्तते अतः एव पूर्वस्य इत्यपि देयम् अव्यवहिते पूर्वसुभयोः तदा परस्यापि प्राप्ति पूर्वस्यापि प्राप्ति तथा पूर्वस्यैव इति तत्र नियमः भवति तत्र सति तृतीयः प्रश्नः वर्तते आद्यन्तौ टकितौ इदं सूत्रं कस्यापवादः एवं च चरेष्टः अत्र कथं न अस्य सूत्रस्य प्रवृत्तिः अत्र प्रथमम् अत्र चरेष्टः इत्यत्र कथं प्रवृत्तिः न भवति तर्हि अत्र आद्यन्तो टकितौ इत्यस्य प्रत्यापरस्य इदम् अपवादभूतं सूत्रं वर्तते तो तत् टा इति प्रत्ययः वर्तते किन्तु अत्र आद्यन्तो टकितौ तु सर्वत्रापि प्राप्तं वर्तते एवं च प्रत्यापरस्य इदम् आद्यन्तो टकितौ अस्य सूत्रस्य अपवादो वर्तते अतः चरेष्टः इत्यत्र टा प्रत्ययः तत्र परे एव भवति एवं च अत्र अन्येन उपायेन प्रत्यापरस्य परत्वात् वर्तते परत्वात् एवं च आद्यन्तो टकितौ कस्य अपवादः आद्यन्तो टकितौ इदं सूत्रं षष्ठी स्थाने योगास्य अपवादः वर्तते यतोहि यदि आगमः न स्यात् तर्हि तत् आगमः भविष्यति यतः आगमः कस्यापि स्थाने न भवति किन्तु यदि तत्तत् स्थले आगमः षष्ठ्यन्त पदम् उद्दिश्य एव बोधः भवति अतः तत् स्थले षष्ठी स्थाने योगः अनेन स्थाने इत्यस्य प्राप्तिः वर्तते यथा तत्र अत्र डासीधुत् इत्यत्र डा इति षष्ठ्यन्तं पदं वर्तते अतः अत्रापि किं वर्तते स्थाने इत्यस्य प्राप्तिः वर्तते किन्तु अपवादत्वात् आद्यन्तो टकितौनेन सूत्रेण आगमः वर्तते अतः आगमः कस्यापि स्थाने न भवति एवं च अपवादस्य लक्षणं वर्तते तद् प्राप्तियोगे अचारितार्थम् तद् अर्थात् बीजमस्ति एवं च तदर्थात् उत्सर्गस्य अप्राप्तियोगे अपवाद सूत्रम् अचारितार्थं भवति तर्हि यदा उत्सर्गं वर्तते
षष्ठी स्थाने योगा अस्य प्राप्तिस्थलं वर्तते यथा हलन्त्यमिति। हाँ। अतः तत्र किं वर्तते आद्यन्तो टकितो अस्य आचारितार्थं वर्तते। यदि चारितार्थं स्यात् तर्हि यत् आद्यन्तो टकितो इदं सूत्रं षष्ठी स्थाने योगा अस्मात् सूत्र अस्य सूत्रसपेक्षया अपवादो न भविष्यति। अग्रे अस्ति स्थान शब्दस्य प्रसंगः अर्थः लोकतः कथं सिद्धः। तत्र दर्भाणां स्थाने सरैः प्रस्तरितव्यमिति लोकन्यायः वर्तते। लोकन्यायः नास्ति खलु, तत्र लोकप्रयोगः। लोकप्रयोगः वर्तते दर्भाणां स्थाने सरैः प्रस्तरितव्यमिति। लोके स्थान शब्द से अधिकरणम दिया था। अधिकरणम् अस्ति, किन्तु अत्र यदि स्वीक्रियते तर्हि तत्र लोके अधिकरणे यदि कश्चित् तिष्ठति तर्हि तत्र अधिकरणं निवर्तते न निवर्तते। यथा हरिः वैकुण्ठं सेते तत्र हरि यदा वैकुण्ठे शयनं करोति तदा वैकुण्ठं न निवर्तते। एवं च यदि अत्र एवं स्वीक्रियते तर्हि इकारापि स्यात् यकारापि स्यात् तर्हि महान् अनिष्टः वर्तते। एवं जाते स्थान प्रसंगा तर्हि प्रसंगा प्रसिद्धा नास्ति। यदि कश्चित् वदति तर्हि नास्ति दर्भाणां स्थाने सरैः प्रस्तरितव्यम् इति लोकप्रयोगः वर्तते। यथा लोके एवमपि अर्थः प्रसिद्धः वर्तते प्रसंगः अपि। बहु समीचीनं। तर्हि अचश्च इत्यतः वृत्तिसा अचश्च ह्रस्व दीर्घप्लुत शब्दैर्यत्राज विधीयते तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते। आद्यन्तौ टकितौ टिट्कितौ यस्योक्तौ तस्य क्रमादाद्यन्तावयवौ स्तः मिदचोऽन्त्यात् परः अचः इति षष्ठ्यन्तम् अचां मध्ये योऽन्त्यस्तस्मात् परस्तस्यैवान्तावयवो मित् स्यात्। षष्ठी स्थाने योगा अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगा बोध्या। तस्मादित्युत्तरस्य पंचमी निर्देशेन क्रियमाणं कार्यं वर्णान्तरेणाभ्यवहितस्य परस्य ज्ञेयम् अलोन्त्यस्य षष्ठी निर्दिष्टस्यान्त्यस्याल आदेशः स्यात्। आदेशः स्यात् च अयमप्यन्त्यस्यैव स्यात् सर्वस्य अनेकाल्चित् सर्वस्य स्पष्टम् अलोन्त्य सूत्रापवादः अष्टाभ्य औष इत्यादौ आदेः परस्य इत्येतदपि परत्वादनेन बाध्यते। परनित्यान्तरंगा स्वरितेनाधिकारः स्वरितत्वयुक्तं शब्दस्वरूपम् अधिकृतं बोध्यम्। तस्यैव सूत्रस्य व्याख्याकार्यः स्वरितेनाधिकारः इति सूत्रं वर्तते। अत्र पदद्वयं वर्तते। स्वरितेन इति तृतीयान्तं पदम्, अधिकारः इति प्रथमान्तं पदम्। इत्थं भूतलक्षणे इत्यनेन सूत्रेण स्वरितेन इत्यत्र तृतीया विभक्तिः संजाता अस्ति। तत्र सूत्रस्य अर्थः वर्तते कञ्चित् प्रकारं प्राप्तस्य लक्षणे तृतीया स्यात्। यथा तत्र उदाहरणं दत्तं जटाभिस्तापसः। तर्हि कश्चन जनः कञ्चित् प्रकारं प्राप्तः तर्हि तद् यद् लक्षणं तस्य प्रकारस्य लक्षणं तस्मात् तृतीया स्यात् इति तात्पर्यम्। यथा जटाभिस्तापसः तर्हि कश्चन तापसत्वं प्राप्तः तर्हि तापसत्वं प्राप्तः यः जनः तल्लक्षणं तापसत्व प्राप्तस्य यत् लक्षणं निमित्तम् अस्ति तत् जटा अस्ति, अतः तस्मात् तृतीया भवति। जटाभिः तापसः इति सिद्ध्यति। तद्वत् अत्रापि अधिकारत्वं प्राप्तः कश्चन शब्दः तर्हि कथं प्राप्तः तल्लक्षणं किं तर्हि स्वरितत्वं। तर्हि अतः अत्र स्वरितशब्देन तृतीया भवति। स्वरितेन अधिकारः। अत्र स्वरितशब्दस्य तथा नास्ति यथा समाहारः स्वरितः, परन्तु अत्र स्वरितः अज्जल उभयनिष्ठ दोषविशेषः, उभयसाधारण दोषविशेषः। स्वरितशब्दः स्वरितत्वपरः भावप्रधानेन अत्र निर्देशः अस्ति। लक्षणम् इत्यस्य किं तात्पर्यम्? लक्षणम् इत्यस्य अर्थः अस्ति लक्षणमर्थात् ज्ञानजनकज्ञानविषयत्वम्। यथा तापसत्वप्रकारकं ज्ञानं नाम अयं तापसः तर्हि तापसत्वप्रकारकं ज्ञानं तज्जनकं ज्ञानं जटाज्ञानं तद् विषयत्वं जटायाम्। अतः जटा इति लक्षणमस्ति। अतः जटा शब्दात् तृतीया भवति। तद्वत् अत्रापि स्वरितशब्देन तृतीया भवति। तर्हि ज्ञानम् अधिकारत्वविशिष्टज्ञानं अधिकारत्वविशिष्टज्ञानमस्ति। स्वप्रकारकत्वसम्बन्धः अधिकारत्वप्रकारकं ज्ञानं
वैशिष्ट्यं च स्वप्रकारकत्व तस्य संबंधे स्वरूपं तु अस्ति कस्य अधिकारत्व प्रकारकं ज्ञानं तस्य अकारः अस्य अयं शब्दः अधिकृतः अयम् अधिकारः इति अच्छा अयम् अधिकारः इति ज्ञानमस्ति तस्य ज्ञानस्य जनकं ज्ञानं तस्य ज्ञानस्य जनकं ज्ञानं स्वरितत्वज्ञानम् अतः तद्विषयत्वं तद्विषयत्वं स्वरितत्वे अतः तस्मात् तृतीयः तस्मात् स्वरितत्वं लक्षणं स्वरितत्वं लक्षणम् अतः लक्षणवाचकात् तृतीयः स्वरितेनादि अग्रे अस्ति संज्ञासूत्रात् अनुवर्तमानं संज्ञापदं स्वरूपपरं भवति इति अस्याः किं तात्पर्यम् स्वरितेनाधिकारः इत्यत्र अपरः पक्षः अस्ति यत् अत्र त्रीणि पदानि सन्ति स्वरिते इति सप्तम्यन्तं न इति अव्ययम् अधिकारः इति प्रथमान्तं तदा अस्य अर्थः भविष्यति स्वरिते दृष्टे सति अधिकारः न अर्थात् अधिकारो निवर्तते यदा कश्चन स्वरितत्वविशिष्टः शब्दः दृश्यते तस्मिन् काले अधिकारः निवर्तते संज्ञासूत्रात् अनुवर्तमानं संज्ञापदं स्वरूपम् अस्ति किं तर्हि कुत्रापि समन्वयः तात्पर्यं किमस्ति संज्ञासूत्रात् अनुवर्तमानं संज्ञापदं संज्ञा संज्ञासूत्रात् अनुवर्तमानं संज्ञापदं यथा स्वरूपपरं कुत्र भवति यथा सुप्तिगन्तं पदमस्ति इत्यस्मात् पदमिति अनुवर्तते एवं च स्वादिष्ट सर्वनामस्थाने अत्रैव गच्छति अतः तत्र स्वरूपपरं भवति एवं च कुत्र न भवति तर्हि सूत्रमस्ति बहुगणवतुडति संख्या न तदा सूत्रमस्ति बहुगणवतुडति संख्या अस्मात् सूत्रात् षडान्ता षट् इत्यस्मिन् सूत्रे संख्या इति पदस्य निवृत्तिर्भवति परन्तु अत्र स्वरूपपरं नास्ति यदि स्यात् तर्हि षडान्ता इति निर्देशः व्यर्थः स्यात् कथं तदा तु भविष्यति संख्या नाम संख्या शब्दः का भविष्यति षडान्ता षट् इत्यस्य सान्तं नान्तं च संख्या इत्याकारकं पदं षट्संज्ञकं भविष्यति परन्तु शान्तं नान्तं संख्या इत्याकारकं तु नास्ति कुत्रापि न लभ्यते अतः आरम्भः एव व्यर्थः भविष्यति अतः अत्र स्वरूपपरं नास्ति तर्हि कुत्रापि कुत्र संज्ञापरं कुत्र संज्ञापरं विशिष्टं लक्षणमस्ति यस्मात् तदनुवर्तते तदीय विधेयतावच्छेदक स्मरणे नास्ति समग्र अग्रे अस्ति अकृतव्यूहाः पाणनीयाः अस्याः अर्थः उदाहरणं च अकृतव्यूहाः पाणनीयाः न कृतः अकृतः न कृतः अकृतव्यूहाः पाणनीयाः तर्हि विशिष्टः ऊहः व्यूहः न कृतः अकृतः अकृतः व्यूहः यैः ते अकृतव्यूहाः ते एव पाणनीयाः इति तात्पर्यमस्ति तर्हि अर्थात विशिष्टः ऊहः अर्थात शास्त्र प्रवृत्ति विषयकः निश्चयः यैः शास्त्र प्रवृत्ति विषयकः निश्चयः न कृतः ते अकृतव्यूहाः ते एव पाणनीयाः शास्त्र प्रवृत्ति विषयकः निश्चयः न कृतः इत्युक्ते तर्हि कुत्रापि तर्हि तदा उच्यते सर्वत्र न निमित्तं विनाशोन्मुखं दृष्ट्वा अर्थात यत्र निमित्तं विनाशोन्मुखम् अस्ति तत्र यैः विशिष्टः ऊहः न कृतः शास्त्र प्रवृत्ति विषयकः तर्कः न कृतः ते अकृतव्यूहाः ते एव पाणनीयाः यथा निमित्त संभाविते भाविते निमित्त विनाश संभाविते भावित्वे निमित्त विनाश संभावे संभाविते शास्त्र प्रवृत्ति विषयकः निश्चयः न कृतः उदाहरणम् अस्य निषेधुषी निषेधुषीमिति उदाहरणमस्ति नि उपसर्गकात् सद् धातोः लिट् लकारः अस्ति तस्य स्थाने क्वसुश्च इत्यनेन क्वसु प्रत्ययः नि सद् क्वसु निषेधुषीमिति अस्ति भविष्यति चिन्ता नास्ति
धातु अस्ति षड्लि विशरण गत्यवसाधनेषु धात्वादेः सह सः सद् इति अवशिष्टम्। इदानीं नि उपसर्गकः सद् धातुः तस्मात् लिट् प्रत्ययः तस्य स्थाने क्वसु प्रत्ययः क्वसु इत्यत्र वस् इति अवशिष्यते तदा नि सद् वस्। अधुना अत्र एवं च लिटं मत्वा तत्र द्वित्वमपि भवति तर्हि सद् सद् स सद् नि स सद् वस् इत्यवस्थायाम् अत एकहल् मध्येनादेशादेर् लिटि इत्यनेन एत्वे अभ्यासलोपे च कृते नि सेद वस्। अधुना अत्र आर्धधातुकस्येड् वलादेः अत्र वलादिः अस्ति अतः अत्र इडागमस्य प्राप्तिः अस्ति। एवं च अत्र इडागमः न भविष्यति अनया परिभाषया कृतव्यूहाः पाणिनीयः। कथमिति चेत् अत्र अग्रे पुनः अस्माभिः उगितश्च इत्यनेन ङीप् प्रत्ययः करिष्यते तस्मिन् काले स्थितिः भविष्यति नि सेद वस् इ। तर्हि अधुना अत्र ङीपम् आश्रित्य नाम भासंज्ञाम् आश्रित्य वसोः सम्प्रसारणम् इत्यनेन वस् प्रत्ययस्य सम्प्रसारणं भविष्यति तदा तत्र उस् इति भविष्यति। तर्हि यदि वसं मत्वा अस्माभिः अलादित्वं मत्वा तत्र इडागमः क्रियते तर्हि तदा तस्मिन् काले सम्प्रसारणत्वात् तस्य बलादित्वं बाध्यते। अतः भावी विनाशं दृष्ट्वा तत्प्रयुक्तं बलादिप्रयुक्तम् इडागम रूपं कार्यम् अस्माभिः न करिष्यति। तदा निषेधुषीमिति हाँ, इति न भवति। इडागमः न भवति निषेधुषीम् इति सिद्ध्यति। अन्तिमः प्रश्नः वर्तते मृजोन्त्यात् परः इति सूत्रं कस्य कस्य अपवादः एवञ्च अत्र पुरस्ताद् अपवादन्यायः कथं न प्रवर्तते। मिदचोन्त्यात् परः इति सूत्रं प्रत्ययः परश्च एतेषां तु अपवादः अस्त्येव। एवं च सर्वेषाम् अस्ति एतद् विषये यदि यत् प्राप्यते अत्र बाधसामान्यचिन्तापक्षः अस्ति अर्थात् मद् विषये यदि यत् प्राप्यते तत् सर्वं मया बाध्यते। यदि यत्र पुरस्ताद् अपवादाः उत्तरान् अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति स्वीक्रियते तदा तु मिदचोन्त्यात् परः इत्यनेन पुनः बाधा न भविष्यति यथा कस्य न भविष्यति प्रत्ययः परस्य अस्य तु बाधा भविष्यति अस्य न भविष्यति प्रत्ययः परस्य एतेषां बाधा भविष्यति षष्ठी स्थाने योगा इत्यस्य एव बाधा भविष्यति प्रत्ययः परस्य एतेषां न भविष्यति। तदा तु यदि कश्चन मित् प्रत्ययः तर्हि सः परे एव भविष्यति यथा रुधादिभ्यः श्नम् अस्ति तर्हि रुद् धातोः परे एव श्नम् भविष्यति तर्हि रुणद्धि इति प्रयोगस्य सिद्धिः न भविष्यति। अतः अत्र बाधसामान्यचिन्तापक्षः आश्रयणीयः तदा एव सर्वेषां बाधा भविष्यति। अतः मिदचोन्त्यात् परः इत्यनेन अनया परिभाषया पुनः रुणद्धि इत्यादीनां सिद्धिः भविष्यति। तर्हि कस्य कस्य अपवादः वर्तते षष्ठीस्थाने योगास्य अपवादः अस्ति प्रत्ययः परश्च एतेषामपि अपवादः अस्ति प्रत्ययः यद् यत् प्राप्यते तत् सर्वं बाध्यते। तर्हि किं किं प्राप्तमस्ति तद् वक्तव्यं प्रत्ययः परः षष्ठीस्थाने योगः समीचीनं। नमो नमः। तर्हि सर्वादवृत्तिः श्राव्या तर्हि आद्यन्तौ टकितौ इत्यतः आद्यन्तौ टकितौ तिट्कितौ यस्य उक्तौ तस्य क्रमादाद्यन्तावयव स्तः मिदचोन्त्यात् परः अचः इति षष्ठ्यन्तम् अचां मध्ये युन्तस्तस्मात् वस्तस्यैवान्तावयवम् यत् स्यात् तस्यैवान्तावयवम् यत् स्यात् षष्ठीस्थाने योगः अनिर्धारितसम्बन्धविशेषः षष्ठीस्थाने योगः बुद्ध्यास्थानं च प्रसङ्गः स्थानान्तरतमः प्रसङ्गे शति शतरिशतमः आदेशः स्यात् तस्मिन् इति निर्दिष्टे पूर्वस्य सप्त यत्र अनेकविधमान्तरं ततः स्थानतान्तरं बलीयः अलुन्त्यस्य षष्ठीनिर्दिष्टस्य अन्त्यालादेशः स्यात्। अग्रे षष्ठीनिर्दिष्टस्य अन्त्यस्यालादेशः स्यात् ङिच्च अयमपि अन्त्यस्यैव स्यात्। सर्वस्य इत्यस्यापवादः आदेः परस्य
आदे सर्वस्य इत्यस्य वाद आदे वर्षे परस्य द्वैतं तत्तस्य आदेर बुद्ध्यं स्वरितेनाधिकार स्वरितत्वयुक्तं शब्दस्वरूपम् अधिकृतं बुद्ध्यं परनित्यन्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः आसीत्तं अस्याः एव परिभाषायाः उदाहरणानि व्याख्याक्रमशः कारय। परात् नित्यस्य उदाहरणं वर्तते तुदति इति इत्यत्र तुदादिभ्यास इत्यनेन सूत्रेण सह सविकरणमपि प्राप्तं वर्तते एवञ्च सार्वधातुकारधातुकयोः इत्यनेन तिप् प्रत्ययमादाय गुणमपि परत्वात् गुणस्य प्राप्तिर्वर्तते अत्र, परन्तु अत्र स इति प्रत्ययः गुण कृतेपि प्राप्त वर्तते अकृतेपि प्राप्त वर्तते, अतः नित्यत्वात् अत्र आदौ सप्रत्ययः भवति। सप्रत्यये सति स इति अपि सार्वधातुकं ङित्वत् इत्यनेन तस्य ङित्वं भवति, ङित्वम् आदाय अत्र गुणं न भवति, अतः तुदति इति रूपं सिद्ध्यति। अग्रे परात् अन्तरङ्गम् इत्यस्य उदाहरणं वर्तते। परात् अन्तरङ्गम् इत्यस्य उदाहरणं वर्तते परात् अन्तरङ्गं ग्रामीणनिकुले उभय इत्यत्र प्रथमचरमतयाल्पार्थकतिपयमासे इत्यनेन सूत्रेण सर्वनामस्थानसंज्ञा प्राप्तिर्वर्तते एवञ्च परत्वात् एवञ्च अन्तरङ्गत्वात् सर्वादीनि सर्वनामानि इत्यनेन सूत्रेण किं सर्वनामसंज्ञा प्राप्तिर्वर्तते, अत्र अन्तरङ्गत्वात् आदौ सर्वादीनि सर्वनामानि इत्यनेन अनेन सूत्रेण सर्वनामसंज्ञा भवति, अतः उभय इति रूपं सिद्ध्यति। एवञ्च अन्तरङ्गत्वं कथमस्ति अत्र? अन्तरङ्गत्वं प्रकृति प्रत्यय उभयमादाय प्रथमचरमतयाल्पार्थकतिपयमासे इत्यनेन सूत्रेण सर्वनामसंज्ञा भवति एवञ्च सर्वादीनि इत्यनेन केवलं प्रकृतिमादाय अत्र सर्वनामसंज्ञा भवति। एवञ्च परात् अववादस्य उदाहरणं वर्तते दधना इति। अत्र परत्वात् अनेकाल्सित् सर्वस्य इत्यनेन सर्वस्य स्थाने अनङ्गादेशः प्राप्तिर्वर्तते एवञ्च ङिच् इत्यनेन ङकारस्य स्थाने अनङ्गादेशः प्राप्तिर्वर्तते एवञ्च अन्त्यस्य अधः स्थाने इकारस्य स्थाने अनङ्गादेशः प्राप्तिर्वर्तते। अत्र अपवादत्वात् अन्त्यस्य इकारस्य स्थाने अनङ्गादेशः भवति, तथा सति दधना इति रूपं सिद्ध्यति। एवञ्च अन्तरङ्गात् नित्यात् अन्तरङ्गस्य उदाहरणं वर्तते ग्रामीणनिकुले। ग्रामीणि इत्यत्र एकोचि विभक्तौ इत्यनेन नित्यत्वात् नुं प्राप्तिर्वर्तते एवञ्च अन्तरङ्गत्वात् ह्रस्वप्राप्तिर्वर्तते। ह्रस्वनपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वस्य प्राप्तिर्वर्तते, अत्र अन्तरङ्गत्वात् आदौ ह्रस्वं भवति तदनन्तरं विभागं भवति, ग्रामीणनिकुले इति सिद्ध्यति। एवञ्च अन्तरङ्गत्वात् अपवादस्य उदाहरणं वर्तते दैत्यारि श्रीशा। दैत्यदहन इत्यत्र अन्तरङ्गत्वात् आद्गुणः इत्यनेन गुणस्य प्राप्तिर्वर्तते एवञ्च अत्र अपवादत्वात् अकस्वर्णदीर्घः इत्यनेन आदौ दीर्घः भवति इति सिद्ध्यति। नित्यात् अपवादस्य उदाहरणं नास्ति। एको एणचि एवञ्च आद्गुणः इति उभय इत्येतद् अन्यतर शास्त्रस्य अपवादं सूत्रं वर्तते आकाशवर्णदीर्घः इति। नित्यात् अपवादस्य उदाहरणं नास्ति। अस्तु, सर्वेषाम् उदाहरणानि जातानि। अग्रे अस्ति यत्र नेकविधम् आन्तर्यं तत्र स्थानत आन्तर्यं बलीयः अस्याः परिभाषायाः सिद्धिः कथं भवति? आदौ स्थानान्तरतमः इत्यस्मिन् सूत्रे स्थानपदं व्यर्थं भवति, यतोहि षष्ठीस्थाने योगः इत्यस्मात् सूत्रात् प्रसङ्गार्थकः स्थानशब्दः सूत्रेऽस्मिन् आगच्छत्येव, अतः स्थानशब्दं व्यर्थं भवति। अतः व्यर्थीभूय ज्ञाप्यते यत् अत्र स्थानशब्दं ताल्वादिस्थानपरम्, अतः अत्र ताल्वादिस्थानपरम्। तथा सति सूत्रस्य अर्थः भवति प्रसङ्गे सति एकस्य स्थाने अनेकेषां वर्णानां प्राप्तौ सत्यां ताल्वादिस्थानेन सदृशतमादेशो भवति इति। एतादृशः अर्थः तु अन्तरतमः इति
इति सूत्रेणैव सिद्धः वर्तते। यतोहि अन्तरतम इति सूत्रस्य अर्थो भवति अस्मिन् सूत्रे षष्ठीस्थाने योगः इत्यस्मात् सूत्रात् स्थाने इति पदम् आगच्छति तर्हि प्रसङ्गे सति सदृशतम आदेशो भवति इति अर्थः भवति। अर्थात् सादृश्य नियामकानि धर्माणि स्थानार्थगुणप्रमाणानि भवन्ति। एवं रीत्या स्थानेन सदृशेनापि किं भवति आदेशो भवत्येव। अतः एतादृशः सिद्धः अर्थः सिद्धः वर्तते। अतः स्थानपदं व्यर्थम् अभ्यर्थीभूय ज्ञाप्यते यत् अत्र स्थानपदं युगविभागद्वारा यत्र अनेकविधमान्तरं तत् स्थानतान्तरं मलीयः इति परिभाषां ज्ञापयति। इदानीं अन्तरतम इति योगः भवति एवं च स्थाने इति द्वितीयो योगः भवति। तथा सति अन्तरतम इति सूत्रस्य अर्थो भवति प्रसङ्गे सति सदृशतम आदेशो भवतु। एवं च स्थाने इति अस्य योगस्य अर्थः भवति अस्मिन् सूत्रे अन्तरतम इति सूत्रात् अन्तरतम इति आगच्छति एवं च षष्ठी स्थानयोगः इत्यस्मात् स्थाने इति पदम् आगच्छति। तथा सति प्रसङ्गे सति सदृश ताल्वादिस्थानेन सदृशतम आदेशो भवतु। एतादृशः अर्थः तु पूर्वमेव सिद्धः वर्तते। अतः सिद्धे सति नियमार्थं भवति इदं। तथा सति अस्य सूत्रस्य अर्थः भवति प्रमाणादिना स्थानेन च यत्र आदेशे प्राप्ते तत्र स्थाने नैव आदेशो भवतु इति अस्य एव तात्पर्यं वर्तते। यत्र अनेकविधमान्तरं तत्र स्थानतान्तरं बलीयः। अस्य उदाहरणं वर्तते चेत् इत्यत्र स्थानादिना स्थानकृतान्तरेण एकारः एकारस्य प्राप्तिर्वर्तते एवं च अर्थ प्रमाणसादृश्येन अकारः आदेशः वर्तते। स्थानकृत आन्तर्येण अत्र किं भवति एकार आदेशः भवति अर्थात् चेता इत्यादि रूपाणां सिद्धिर्भवति। अग्रे अस्ति तस्मादित्युत्तरस्य अत्र उत्तरस्य इति किम्? तस्मादित्युत्तरस्य तस्मादित्युत्तरस्य इत्यत्र उत्तरस्य किम्? तस्मादित्तरस्य इति सूत्रे उत्तरस्य इति न स्यात् तर्हि का आपत्तिः का समस्या? तस्मादित्युत्तरस्य इति सूत्रे यदि उत्तरस्य न स्यात् तर्हि तत्र दुनियां किमपि विशिष्टं लिखितमस्ति। अग्रे अस्ति षष्ठे स्थाने योगा अत्र स्थान शब्दस्य कोऽर्थः कथं च समन्वयः? षष्ठी स्थाने योगः इत्यस्मिन् सूत्रे स्थान इति शब्दस्य अर्थः भवति प्रसङ्गः। यद्यपि लोके स्थानशब्दस्य अर्थः भवति अधिकरणं यथा शिवस्थानं वैकुण्ठः शिवस्थानं कैलासः विष्णुस्थानं वैकुण्ठः। तथापि यदि शास्त्रेपि स्थानशब्देन अधिकरणार्थः स्यात् तर्हि किं भवति इको एणचि इत्यत्र किं भवति एक भिन्ने यण् भवतु इत्यर्थः भवति। अजव्यवहितपूर्वत्व विशिष्ट एक भिन्नः यण् भवतु इत्यर्थः भवति। यदि स्थान एक अभिन्न यण् भवतु एक न गच्छति यदि अधिकरण स्यात् तर्हि एक अभिन्नः यण् भवतु इत्यर्थः भवति। अधिकरणम् आदेय एकं भवति भिन्नं भवति। अभिन्नः कथम्? कुत्रापि न मिलिष्यति। अरे एक किमस्ति अधिकरणं वर्तते शब्दे एकभिन्न अधिकरणम् इति तु भवति क्या? किन्तु या न भवति क्या? न भवति। अतः अत्र स्थानशब्दः प्रसङ्गार्थकः। अतः निवृत्तिः न भविष्यति क्या? निवृत्तिर् न भविष्यति। यण् तु भवति परन्तु इत्यस्य निवृत्तिर् न भविष्यति। तस्मात् दोषः वर्तते। अतः स्थानशब्दं प्रसङ्गार्थकः प्रसिद्धः वर्तते। यतोहि दर्वाणां स्थाने सरहि प्रस्तरितव्यम्। स्थानशब्दस्य केवलं प्रसङ्गः इति किं तात्पर्यम्? अत्र शास्त्रे प्रसङ्ग इत्यस्य तात्पर्यं वर्तते आहार्यज्ञानरूपा या आपत्तिः तद्रूपैव अत्र ग्राह्यः। तथा सति इको एणचि इति सूत्रस्य अर्थः भवति अजव्यवहितपूर्वत्व विशिष्ट यण् आज घटित बुद्धौ एक घटित बुद्धौ यण् घटित बुद्धिं कर्तव्यं बुद्धिः कर्तव्या। अरे तो आहारे ज्ञानं कथम् अस्ति
किं विषयकं ज्ञानम् आहारे ज्ञानम् यतो हि आहार इति अस्य तात्पर्यं वर्तते बालसमकालिक इच्छाजन्य ज्ञानम् आहार ज्ञानम् तर्हि अत्र कथं किं बालितं अत्र सुधि उपासे इति ज्ञानं प्रति सुधाय उपासे इति ज्ञानं बाधितं वर्तते अतः एतादृशम् आहार ज्ञानं वर्तते बाधकं वर्तते अतः तद् ज्ञानं ज्ञानविषयत्वम् आहारे सुधाय उपासे इत्यत्र अस्ति अतः सुधाय उपासे इति आहार ज्ञानं यकारे इकार ज्ञानम् आहारे क्या यकारे इकार तो विशिष्ट यकारे इकार ज्ञानं ज्ञानं सुधि इत्याकारकं ज्ञानं तद् आहारे आहारे ज्ञानं अस्तु ठीक। हो गया हो अग्रे भी अस्ति नास्ति नास्ति अस्तु वृत्तिश्राव्या अथ परिभाषा प्रकरणम् इको गुणवृद्धि गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयते तत्रैका इति षष्ठ्यन्तं पदमुपतिष्ठते अचश्च ह्रस्वदीर्घप्लुत शब्दैर्यत्राज विधीयते तत्र अचः इति षष्ठ्यन्तं पदमुपतिष्ठते आद्यन्तौ टकितौ टित्कितौ यस्योक्तौ तस्य क्रमादाद्यन्तावयवौ स्तः विदचोऽन्त्यात् परः अचः इति षष्ठ्यन्तम् अचां मध्ये योऽन्त्यस्तस्मात् परस्तस्यैवान्तावयवौ स्यात् षष्ठी स्थाने योगा निर्धारित संबंध विशेषा षष्ठी स्थाने योगा बुद्ध्या स्थानञ्च प्रसंगः स्थानेन्तरतमः प्रसंगे सति सदृशतमः आदेशः स्यात् तस्मिन्निति निर्दिष्टे पूर्वस्य सप्तमी निर्देशेन विधीयमानं कार्यम् आदेः परस्य यद् विहितं तत्तस्यादेर्बोध्यम् अलोन्त्यस्य इत्यस्यापवादः अनेकाल् सर्वस्य स्पष्टम् अलोन्त्यसूत्रापवादः अष्टाभ्य औस् इत्यादौ आदेः परस्य इत्ते तदपि परत्वादनेन बाध्यते स्वरितेनाधिकारः अस्याः पङ्क्ते अष्टाभ्य औस् इत्यादौ अस्याः पङ्क्तेः कः आशयः वर्तते अष्टाभ्य औस् अष्टञ्जस इत्यवस्थायाम् आदेः परस्य इति अस्य सूत्रस्य अपि प्राप्ति अस्ति वर्तते एवं च अनेकाल् सर्वस्य इत्यस्यापि प्राप्ति वर्तते सूत्रयोः अर्थः कः वर्तते अनेकाल् सर्वस्य कः अर्थः अनेकाल् सदादेः सर्वस्य स्थानिनः स्थाने भवति आदेपरस्य परशब्दम् उच्चार्य यत् कार्यं विहितं तत् आदेः अलस्य स्थाने परशब्दम् उच्चार्य परस्य यत् कार्यं विहितं तत् आदिनः स्थानिनः आदेः अलबोध्यम् समन्वय अष्टञ्जस् तो अष्टाभ्य औस् इत्यनेन सूत्रेण विधीयमानं कार्यम् औसादेशः औसादेशः तो अनेकाल से सर्वस्य जो औसादेशः वर्तते सा सित वर्तते अतः सित्वात् सर्वस्य स्थानिनः स्थाने प्राप्ति वर्तते एवं च आदेः परस्य अस्य सूत्रस्य समन्वयः कथं भवति यत् परशब्दमुच्चार्य तो अष्टं शब्दात् परस्य तर्हि पर इत्यस्य लाभः कथं भवति तस्मादित्यत्रस्य तदा परशब्दमुच्चार्य तत्र परस्य स्थाने विधीयमानं कार्यम् औसादेशः तत् स्थानिनः आदेः अल् आ इति तस्य स्थाने प्राप्तः बाधकः अनेकाल् सर्वस्य और बाध्यः आदेः परस्य इति इको गुणवृद्धि अत्र गुणपदं यदि न दीयते उपादानं न क्रियते तर्हि का समस्या इको गुणवृद्धि सूत्रे यदि गुणपदस्य उपादानं न स्यात् तर्हि यत्र सूत्रस्य अर्थः का भविष्यति यत्र वृद्धेः विधानं यत्र वृद्धि विधीयते यत्र गुणवृद्धि इत्यस्य उपादानं न क्रियते तर्हि समग्रस्य यत्र गुण भवति यत्र वृद्धि भवति तत्र इकायति षष्ठ्यन्तं नाम अनुवृत्त्या तु गुणवृद्धि शब्दः आगच्छति तदा यत्र नाम स्वरूपपरं तद् भविष्यति तदा यत्र गुणशब्दः वर्तते एवं च यत्र वृद्धि शब्दः वर्तते तत्र इकायति षष्ठ्यन्तं गुणवृद्धि अनुवृत्ति न क्रियते क्या अनुवृत्ति न क्रियते तदा फलितं भवति तर्हि अर्थात् यत्र गुणस्य विधानं भवति वृद्धेः विधानं तत्र इकायति षष्ठ्यन्तं भवति एतादृशा एव अर्थः स्वीक्रियते तर्हि को दोषः कुत्र दोषः अस्ति कुत्रापि एवं भूतं यत्र गुणस्य विधानं भवति किन्तु गुणशब्देन न भवति
तत्र तु किमस्ति वृद्धि वृद्धि एवमेव गुणस्यापि कुत्रापि अस्ति यत्र किमस्ति गुणशब्देन विधानं नास्ति अपि तु गुणस्य विधानं तदादिनाम इत्यादिषु किमस्ति गुणस्य विधानमस्ति गुणशब्दमुच्चार्य गुणस्य विधानं तादृशः तत्र भविष्यति। आम्। आद्यन्तवस्तु उदाहरणं चरेष्टः श्रेष्ठ इति अस्य उदाहरणं वर्तते। उदाहरण प्रत्यापरस्य प्रत्यय प्राङ्क्षस्य इत्यत्र किं भवति कित् कित् अस्ति कित् अस्ति कित् कित् अस्ति कित् अस्ति कितः कुत्रापि अस्ति सन्तः सन्तः नश्च नश्च नान्तात् परस्य सस्य दृढः इको गुणवृद्धि एको गुणवृद्धि गुणवृद्धि शब्दाभ्यां यत्र गुणवृद्धि विधीयते तत्र एका इति षष्ठन्तं पदम् उपतिष्ठते। अचश्च हर्षदीर्घ प्लस शब्दैः यत्राद् विधीयते तत्र अचः इति षष्ठन्तं पदम् उपतिष्ठते। आद्यन्तौ टकितौ तिट्कितौ यस्य उक्तौ तस्य क्रमाद्यादन्तावयवौ अलोन्त्यस्य अलोन्त्यस्य षष्ठी निर्दिष्टस्य अन्तस्य आदेशः स्यात्। गिच्च अयमपि अन्त्यस्यैव स्यात्। अलोन्त्यसूत्रापवादः आदेः सर्वस्य इत्यस्यापवादः आदेः परस्य यद्विहितं ततश्चादेर्बोध्यम् अनेकात् अलोन्त्यस्य इत्यस्य अलोन्त्यस्य इत्यस्यापवादः अनेकास्य सर्वस्य स्पष्टम् अलोन्त्यसूत्रापवादः अष्टाभ्य औस् इत्यादौ आदेः परस्य इत्येतदपि परत्वाद् अनेन बाध्यते। स्वरितेनाधिकारः स्वरतत्वयुक्तं शब्दस्वरूपम् अधिकृतं बोध्यं परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः असिद्धं बहिरङ्गमन्तरङ्गे अकृतव्यूहाः पाणनीयाः निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति इत्यर्थः इति परिभाषा प्रकरणम्। परनित्यान्तरङ्गानाम् उत्तरोत्तरं बलीयः तर्हि अत्र नित्यात् अन्तरङ्गं बलीयः अस्य उदाहरणं किमस्ति? नित्यात् अन्तरङ्गं बलीयः इत्यत्र ग्रामणीनि कुले इति उदाहरणमस्ति। अत्र ग्रामणी शब्दः वर्तते दीर्घ इकारान्तः शब्दः वर्तते नपुंसकलिङ्गे विद्यमानः वर्तते कुलशब्दस्य यतोहि विशेषणम् अस्ति। ग्रामं नयति यत् कुलमिति ग्रामणी कुलमिति। रत्वं पूर्वपदात् संज्ञायां वर्तते। वार्तिकमेव अस्ति अग्रग्रामाभ्यां नयतेर्नो वाच्यः वार्तिकमस्ति। तर्हि स्मरणं नास्ति तस्य। अस्तु तर्हि ग्रामणी इति दीर्घ इकारान्तः शब्दः वर्तते तर्हि नपुंसकलिङ्गे अस्ति अत्र ह्रस्वो नपुंसके प्रातिपदिकस्य अनेन सूत्रेण ग्रामणी इत्यस्य ह्रस्वोपि इति अदन्तस्य शब्दस्य ह्रस्वोपि प्राप्तः वर्तते। एवञ्च ग्रामणी औ तस्य स्थाने नपुंसकात् चैतन्यस्य सी भवति तदा ग्रामणी इ इत्यवस्थायां नपुंसकस्य नाम इकोचि विभक्तौ इत्यनेन सूत्रेण अत्र नुम् इत्यस्यापि प्राप्तिः वर्तते। तर्हि कृते च नुमि तत्र अत्र तु परस्परं सूत्रयोः विरोधः न दृश्यते। विरोधः तु नास्ति परन्तु कस्य प्रति सर्वादौ भवति तर्हि नित्यापेक्षा अन्तरङ्गस्य प्रति आदौ भवति अत्रैव तात्पर्यमस्ति। विरोधः नास्ति तत्र भविष्यति नुमपि भविष्यति विभक्तिं विनैव तत्र ह्रस्वः भविष्यति। ह्रस्वो नपुंसके प्रातिपदिकस्य तदैव तु अन्तरङ्गमस्ति अन्यथा अन्तरङ्गत्वं कुतः आगमिष्यति। यदि सर्वादौ नुम् क्रियते तदा ह्रस्व नपुंसके प्रातिपदिक इत्यस्य प्राप्तिः नास्ति। अतः ह्रस्व नपुंसके प्रातिपदिक इत्यस्य आदौ प्रवृत्तिः कर्तव्या। अन्तरङ्गत्वात् अपवादस्य किम् उदाहरणमस्ति? अन्तरङ्गत्वात् अपवादस्य उदाहरणमस्ति दैत्यादि शीर्षः इति। अत्र समन्वयः कर्तव्यः। अत्र दैत्यादि इत्यत्र दैत्य
हाँ। सर्वे जानन्ति तत्र संधि विच्छेदे किमर्थं विलम्बः अरे ये तो सर्वे जानन्ति देशधनहि देखानि श्रीसा श्रीधन श्रीसा न स्मर्यते समन्वय न कवि कर्तुं शक्नोमि। अरे तो अन्तरङ्गा किमपि मया भिन्नम् उदाहरणं प्रदर्शितमासीत्। आद्यन्तौ इत्यत्र समासः कथम् अत्र सामर्थ्यमस्ति न वा? आद्यन्तौ टकितौ इत्यत्र आदिश्च अन्तश्च इति आद्यन्तौ द्वन्द्वसमासः वर्तते। तर्हि समुदायस्य समुदाये अन्वयः वर्तते खलु। कुत्र कथं प्रथमं द्वन्द्वस्य अनुपत्तिदेया अनन्तरं अनन्तरं समाधानं। समाधानं तत्र आद्यन्तौ टकितौ इति अस्ति, तत्र आदिशब्दस्य टित् इत्यत्र अन्वयः वर्तते, एवञ्च अन्त्यशब्दस्य कित् इत्यत्र अन्वयः वर्तते। अतः स एक धर्मावच्छिन्नस्य एक धर्मावच्छिन्न संसर्गेण एक धर्मावच्छिन्ने अन्वयः नास्ति, अपितु भिन्न भिन्न स्थले अन्वयः वर्तते। अतः अत्र असहविवक्षा भवति, नाम सहविवक्षा नास्ति। द्वन्द्वसमासः तु तत्रैव भवति यत्र सहविवक्षा भवति, अतः च सहविवक्षा नास्ति। अतः द्वन्द्वसमासस्य अनुपत्तिः वर्तते। तदा द्वन्द्वसमासः कथं कृतः अत्र, तर्हि अत्र आद्यन्तसमुदायस्य टकितौ समुदाये अन्वयः वर्तते स्वविशिष्टत्वसम्बन्धेन। स्वघटक न स्मर्यते। आद्यन्तौ टकितौ इति सूत्रं कस्य अपवादः अस्ति? अपवादभूतमस्ति। षष्ठीस्थानीयो व्यक्तिस्य अपवादः सर्वेषां नास्ति, नाम अन्ये ये अपवादाः सन्ति, अन्ये ये उत्सर्गाः सन्ति, तेषाम् अपवादः नास्ति। यदि सर्वेषां स्यात् तदा चरेष्ठः इत्यत्र ट इति टित् वर्तते, अतः प्रत्ययोऽपि वर्तते, अतः प्रत्ययः परस्य इत्यनेन तु परस्य चर् धातुः परः अस्य परे अस्य सूत्रस्य अस्य प्रत्ययस्य प्राप्तिः वर्तते। टित्वात् चर् इति रेफस्य स्थाने भविष्यति इति आपत्तिः वर्तते। रेफस्य स्थाने अथवा ततः आदौ धातोः आदौ भविष्यति। नाम धातुः आदौ भविष्यति। जब धातु भविष्यति आदौ भविष्यति। ते सर्वापवादत्वं कथं निषेधते, कथं वार्यते? अनन्तरस्य विद्रेवा भवति निषेधो वा इति आद्य निषेधो वा। तर्हि सूत्रमस्ति तिङ्गतिङ्गः इति सूत्रमस्ति। अतिङन्तात् परं तिङन्तं निहन्यते इति मनो तस्य अनुदात्तं भवति। तदा अग्निमीळे इत्यत्र अग्निमिति अतिङन्तम् अस्ति, अस्मात् परं तिङन्तं ईळे इति अस्य निघातो भवति। यदा उत्तरस्य इति न दीयते तदा यदा विपर्यासो भविष्यति, नाम ईले अग्निमित्यत्रापि ईले इत्यस्य स्थाने ईले इत्यस्य अत्रापि अनुदात्तः भविष्यति। सः न स्यात्। अनेकालसित् सर्वस्य अत्र अनेकालग्रहणं किमर्थम्? अनेकालसित् सर्वस्य यदि अनेकालग्रहणं न क्रियते तदा अलोन्त्यस्य सूत्रस्य दोषः कुत्र अस्ति सिद्धान्ते? रामैः इति प्रयोगः अस्ति। आमां रामैः इति प्रयोगः अस्ति। यतोहि तत्र कथं न सिद्ध्यति इति चेत् तदा उच्यते, नाम तत्र तात्पर्यमस्ति अनेकालग्रहणं न क्रियते, अपि तु निर्दिश्यमानस्यादेशाः भवन्ति इत्यनेनैव कार्यं सर्वं चलिष्यति। नाम अतो भिष ऐस् इत्यत्र निर्दिश्यमानमस्ति भिष इति, तस्य स्थाने ऐसादेशो भविष्यति। तदा उच्यते यत्र आपत्ति इयं वर्तते यत् अलोन्त्यसूत्रेण तत्र अन्त्यस्य स्थाने भविष्यति ऐसादेशः, तदा उच्यते अलोन्त्यसूत्रस्य नियामकं सूत्रं भविष्यति गिच्च इति सूत्रं। यतोहि अलोन्त्यसूत्रेणापि प्राप्तमस्ति यत्
षष्ठी निर्दिष्टस्य अन्तस्य आदेशः स्यात् इति एवं च गित् गिच् च अनेनापि प्राप्तमस्ति यद् गित् यः आदेशः भवति सापि अन्तस्य स्थाने भविष्यति तदा गिच् इत्यनेन सूत्रेण यः अर्थः समागतः स पूर्वसूत्रेण सिद्धः वर्तते अतः सिद्धे सति आरभ्यमाणो विधिर्नियमः कल्प्यते इति चेत् तर्हि यः गित् आदेशः भवति स एव अन्त्यस्य स्थाने भवति इति अर्थः लभ्यते अतः अयं गित् आदेशः नास्ति ऐस् इति आदेशः गित् आदेशः तु नास्ति अतः अन्त्यस्य स्थाने न भविष्यति समग्रस्य स्थाने भविष्यति परम् आपत्तिः वर्तते आदेः परस्य इत्यनेन तत्र भकारस्य स्थाने भविष्यति यतोहि अत्रापि तस्मादित्यस्य उत्तरस्य आगच्छति अतो विशेषस्य तत्र तर्हि अदन्तात् अङ्गात् परस्य भृशः स्थाने ऐस् आदेशः भवति इति अर्थः भवति तदा परशब्दम् उच्चार्य अत्र परस्य भृशः स्थाने ऐस् आदेश ऐस् इत्यस्य विधानं वर्तते अतः आदेः अलानां भकारस्य स्थाने तत्र ऐस् आदेशः पति इयमेव आपत्तिः मुख्य आपत्तिः वर्तते तदर्थम् अनेकालित्यस्य ग्रहणं क्रियते यदा अनेकालित्यस्य ग्रहणं क्रियते तदा अनेकाल आदेशत्वात् आदि परस्य सूत्रस्य अपवादो भविष्यति परिभाषा सूत्रस्य लक्षणं किम् परिभाषा सर्वेषां सूत्राणां विवेचनं सञ्जातम् इदानीं परिभाषा सूत्रस्य लक्षणं स्वदेशे वाक्यार्थ बोध जनकत्वे सति विधि शास्त्र एक वाक्यतया महालक्ष्य संस्कारक महावाक्यार्थ बोध जनकत्वम् इति संज्ञासूत्रे तु व्यक्तिः कथं नाम संकेत ग्राहक भिन्नत्वे इत्यपि दीयते तत्र भिन्नत्वम् इत्यस्यापि निवेशः